दशांगन्यासः ओम नमः ओम नमः नम नमः नम नमः मों नमः मोम नमः भं नमः भं नमः गं नमः गं नमः वन नमः वन नमः तेन नमः तेन नमः रुम नमः रुम नमः द्राम नमः द्राम नमः यम नमः यम नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व माम् भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरे एभ्योऽथघोरे एभ्यो घोरघोरतरेभ्यः अघोरे एभ्योऽथघोरे एभ्यो घोरघोरतरेभ्यः सर्वे एभ्यः सर्वशर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः सर्वे एभ्यः सर्वशर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तन्नो रुद्रः प्रचोदयात् ईशान सर्वविद्यानामीश्वरः सर्वभूतानाम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो शिवो मे अस्तु सदा शिवो हंस गायत्री अस्य श्री हंस गायत्री महामंत्रस्य अस्य श्री हंस गायत्री महामंत्रस्य अव्यक्त परब्रह्म ऋषिः अव्यक्त परब्रह्म ऋषिः अनुष्टुप् छन्दः अनुष्टुप् छन्दः परमहंसो देवता परमहंसो देवता हंसां बीजं हंसां बीजं हंसीं शक्तिः हंसीं शक्तिः हंसों कीलकं हंसों कीलकं परमहंस प्रसाद सिद्ध्यर्थे जपे विनियोगः परमहंस प्रसाद सिद्ध्यर्थे जपे विनियोगः
हंसामङ्गुष्ठाभ्यां नमः हंसामङ्गुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसों मध्यमाभ्यां नमः हंसों मध्यमाभ्यां नमः हंसै मनामिकाभ्यां नमः हंसै मनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः हंसां हृदयाय नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसीं शिरसे स्वाहा हंसों शिखायै वषट हंसों शिखायै वषट हंसैं कवचाय हुम हंसैं कवचाय हुम हंसों नेत्रत्रयाय वौषट हंसों नेत्रत्रयाय वौषट हंसः अस्त्राय फट हंसः अस्त्राय फट भोर्भुवस्सुवरोमिति दिग्बन्धः भोर्भुवस्सुवरोमिति दिग्बन्धः ध्यानम् ध्यानम् गमागमस्तं गमनादिशून्यम् गमागमस्तं गमनादिशून्यम् गमागमस्तं गमनादिशून्यम् चिद्रूपदीपं तिमिरापहारम् चिद्रूपदीपं तिमिरापहारम् चिद्रूपदीपं तिमिरापहारम् पश्यामि ते सर्वजनान्तरस्थम् पश्यामि ते सर्वजनान्तरस्थम् पश्यामि ते सर्वजनान्तरस्थम् नमामि हंसं परमात्मरूपम् नमामि हंसं परमात्मरूपम् नमामि हंसं परमात्मरूपम् हंस हंसाय विद्महे परमहंसाय धीमहि हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् तन्नो हंसः प्रचोदयात् हंस हंसेति यो ब्रूयात् हंस हंसेति यो ब्रूयात् हंस हंसेति यो ब्रूयात् हंसो नाम सदाशिवः हंसो नाम सदाशिवः हंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा एवं न्यासविधिं कृत्वा एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत् ततः सम्पुटमारभेत् ततः सम्पुटमारभेत् ततः